ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे. सार्वधातुक लङ्लकार अनदन्ताङ्गानां परस्मैपदी धातूनां सिद्धप्रत्ययाः प्रथमपुरुषः तु ताम् अन् मध्यमपुरुषः स तं त उत्तमपुरुषः अं व म अनद्यतने लङ् अदभक्षणे प्रथमपुरुषः आदत् आताम् आदन् मध्यमपुरुषः आदः आतम् आत उत्तमपुरुषः आदम् आस्व आस्म डुदान्यदाने अददात् अदत्ताम् अददुः अददाः अदत्तम् अदत्त अददाम् अदद्व अदद्म शून्य अभिषवे असुनोत् असुनुताम् असुन्वन् असुनोः असुनुतम् असुनुत असुनवम् असुन्व असुनुव असुन्म असुनुम रुधिर् आवरणे अरुणत् अरुन्धाम् अरुन्धन् अरुणः अरुणत् अरुन्धम् अरुन्ध अरुणधम् अरुन्ध्व अरुन्ध्म तनुविस्तारे अतनोत् अतनुताम् अतन्वन् अतनोः अतनुतम् अतनुत अतनवम् अतन्व अतनुव अतन्म अतनुम डुक्रीञ् द्रव्यविनिमये अक्रीणात् अक्रीणीताम् अक्रीणन् अक्रीणाः अक्रीणीतम् अक्रीणीत अक्रीणाम् अक्रीणीव अक्रीणीम ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे